जानकीकृतं पार्वतीस्तोत्रम्। जानक्युवाच शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणि सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिमरमज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्वाशुभविनाशिने सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातने साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वा नारायणी नमोऽस्तु ते। लज्जा मेधा तुष्टि पुष्टि शान्ति सम्पत्तिवृद्धयः एतास्तव कलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्करसौभाग्ययुक्ते सौभाग्यदायिने हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रेणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या तालवन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात् परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। इति श्रीब्रह्मवैवर्ते श्रीकृष्णजन्मखण्डे जानकीकृतं पार्वतीस्तोत्रं सम्पूर्णम्।